हरिद्वार गंगा नद्याः तटे एव वयं निवासं कृतवन्तः। अत्र विल्ला मातृकया अत्र सर्वं सज्जीकरणं कृतवन्तः। अस्माकं विल्ला संख्या अस्ति एकाधिकशताधिकसहस्रं 1101 इति अस्माकं विल्ला। अत्र केवलम् एतस्मिन् मध्ये 6 तादृशं गृहाणि सन्ति। गंगा नदी अहं पूर्वमेव दृष्टवान्, तत्र अस्ति पृष्ठे। बहु सम्यक् रीत्या विल्लारूपेण विल्ला मातृकया अत्र सर्वं सज्जीकरणं कृतवन्तः। अत्र आम्रवृक्षमस्ति, अत्र आम्रफलानि सन्ति अपि सम्यक् एव। अद्य 26-द्विसहस्रतमस्य वर्षस्य जून् मासस्य 20 दिनाङ्कः। इदानीम् अहं बहिः गच्छन् अस्मि। पूर्वमहं त्रिट्टिम् उक्तवान्। अमत्रा बै द ग्याङ्कस् इति एतस्य स्थानस्य नाम। अमत्रा बै द ग्याङ्कस् अत्र ग्राम अन्तरीक्षे एव अस्ति। बहु सम्यक् स्थानं, सुरक्षितमपि। अत्र वन्यमृगसंरक्षणस्य कृते अत्र विद्युत् भित्तिः अपि अस्ति। अत्र लघु वैद्युतिचालनं भवति, अतः वन्यमृगाः यदि आगच्छन्ति चेत् तेषां कृते अन्तः आगन्तुं कठिनं भवति। अमत्रा बै द ग्याङ्कस् इति स्थानस्य